ನಮಸ್ಕಾರ ಭಕ್ತರೆ ಇವತ್ತು ಪ್ರದೋಷ ಈ ಪ್ರದೋಷ ಶನಿವಾರದ ದಿನ ಬಂದಿರುವುದರಿಂದ ಈ ಪ್ರದೋಷವನ್ನು ಶನಿ ಪ್ರದೋಷ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ ಇಂದು ನಾವು ಶ್ರೀ ಶಿವ ಅಷ್ಟೋತ್ತರ ಶತನಾಮಾವಳಿಯಿಂದ ತೆಗೆದುಕೊಂಡಿರುವ ಎರಡು ಸರಳ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರಗಳನ್ನು ಕೇಳೋಣ ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿದರೆ ದುಷ್ಟಶಕ್ತಿಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಜೀವನದಲ್ಲಿ ಹಣದ ಕೊರತೆ ಬರುವುದಿಲ್ಲ ಪಾಪನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಮೃತ್ಯು ಭಯ ದೂರವಾಗುತ್ತದೆ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಅನೇಕ ಜನ್ಮ ಗತಿಂ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಹೀಗಿದೆ ಪ್ರಯತ್ನದಿಂದ ಉದ್ಯೋಗವಂತನಾದ ಯೋಗಿಯು ಪಾಪ ಪರಿಶುದ್ಧನಾಗಿ ಅನೇಕ ಜನ್ಮಗಳಿಂದಾದರೂ ಸಿದ್ಧಿಯನ್ನು ಹೊಂದಿ ಬಳಿಕ ಉತ್ತಮ ಗತಿಯನ್ನು ಹೊಂದುವನು ಎಂದು ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರವಿರುವ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ನಮ ಶಿವಾಯ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಭಕ್ತರೇ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ ಓ ನಮಃ ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ओ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ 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 मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय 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 नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ अन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः न्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय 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 नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ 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 मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः ॐ मन्धकासुरसूदनाय नमः ॐ कैलासवासिने नमः